केवल्लभा श्रीमान् अप्रमेयपराक्रमः इत्येतानि जन्नित्यं मद्भक्ता श्रद्धयान्वितः अश्वमेधादिकं दलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्धिर्वैर्नथे संकुत्सं करुणार्वरं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलकिलकं राघवं रावणारिं रामाय जयवेदसे रघुनाथाय नाथाय सीताय पतये नमः श्री राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम शरणं भव राम राम चरणो मनसा स्मरामि चरणो वचसा गृहामि श्रीरामचन्द्रचरणो चरणो शरणं प्रपद्ये